श्री देवी अथर्वशीर्षम शाक्त तंत्र का एक अत्यंत प्रभावशाली और गोपनीय स्रोत है जो देवी को ब्रह्म स्वरूपा मानता है। दुर्गा सप्तशती का यह पाठ वाक सिद्धि, शत्रुओं का नाश, संकट मुक्ति, ज्ञान प्राप्ति के लिए नित्य पढ़ा जाता है। इसमें देवी की शक्ति, प्रकृति और माता के रूप को नमन किया गया है। सर्वे वै देवा देवीमुपतस्थु काशित्वं महादेवीति सा ब्रवीतहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च। ॐ सर्वे वै देवा देवीमुपतस्थु काशित्वं महादेवीति सा ब्रवीतहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च। अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमञ्जाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहरुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहमित्रावरुणावुभौ बिभर्मि अहमिन्द्राग्नि अहमश्विनावुभौ अह सोमं त्वष्टारं भूषणं भगं दधामि अह विष्णुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहराष्ट्री सङ्गमनि वसुनाञ्चिकितु हि प्रथमाय गयनाम् अहं सुवे पितरमस्य मूर्धन्ममयो निरप्स्वन्त समुद्रे य एवं वेद स दैवीं सम्पदमप्नोति ते देवा ब्रुवन्नमो देव्यै महादेवे शिवायै सततं नमः नमः प्रकृते भद्रायै नियता प्रणता स्मतां तामग्निवर्णां तपसा ज्वलन्ति वैरोचनि कर्मफलेषु जुष्टम् दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्र्यै ते नमः देवी वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रेशमूर्जं दुहानाधेनुर्वागस्मानुपसुष्टुतैतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरम् सरस्वतीमदितिं दक्षदुहितरं नमाम पावना शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्हजनिष्टदक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धव कामो योनि कमला वज्रपाणिर्गुहा हशा मातरिश्वा
सर्वतः शेषाष्टो वसव शेषैकादश रुद्राः शेषा द्वादशादित्याः शेषा विश्वे देवा सोमपा असोमपाश्च शेषा यातु धाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः शेषा सत्त्वरजस्तमांसि शेषा ब्रह्मविष्णुरुद्ररूपिणी शेषा प्रजापतीन्द्रमनवः शेषा ग्रहनक्षत्रज्योतिषी कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणी देवीं भुक्तिमुक्तिप्रदायिनी अनन्तां विजया शुद्धां शरण्यां शिवदां शिवां वियदीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मयतय शुद्धचेतसः ध्यायन्ति परमानन्दमयज्ञानाम्बुराशयः वाङ्माया ब्रह्मसोस्तस्मात् षष्ठं वक्त्रसमन्वितम् सूर्यवामश्रोत्रबिन्दुसंयुक्तष्टातृतीयकः नारायणेन सम्मश्रो वायुश्चाधरयुक्ततः विच्चेन वारणकोर्णः स्यान्महदानन्ददायकः हित्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभाम् पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुघां भजे नमामि त्वां महादेवी महाभयविनाशिनीं महादुर्गप्रशमनी महाकारुण्यरूपिणीम् यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एकैव विश्वरूपिणी तस्मादुच्यते नैका अतएवोच्यते अज्ञेयानन्ता लक्ष्या जैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं
नमामि भवभीतोऽहम् संसारार्णवतारिणी इदमथर्वशीर्षं योधीते स पञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षमत् ज्ञात्वा योर्चान् स्थापयति शतलक्षं प्रजप्त्वापि सोर्चा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्याविधि स्मृतः दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्या प्रसादतः सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति एवं वेद इत्युपनिषत् इति श्रीदेव्यथर्वशीर्षम् सम्पूर्णम् ॐ सर्वे वै देवा देवीमुपतस्थु काशी कासित्वं महादेवीति सा ब्रवीतहं ब्रह्मस्वरूपिणि मन्दः प्रकृतिपुरुषात्मकं जगत् शून्यं चाशून्यं च अहमानन्दानानन्दो अहं विज्ञानविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक् चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवै अहं मित्रावरुणावुभौ बिभर्मि अहमिन्द्राग्नि अहं
धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रिं ब्रह्मस्तुतां वैष्णवी स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवाम् महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्हजनिष्टदक्षया दुहिता तव तां देवान्वजायन्त भद्रा अमृतबन्धव कामो योनिः कमलावज्रपाणिर्गुहा हसा मातरिश्वाब्रमिन्द्र पुनर्गुहा सकला मायया च पुरुच्यैषा विश्वमातादिविद्योम् एषात्मशक्ति एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या एवं वेद स शोकं धरति नमस्ते अस्तु भगवति मातरश्मान् पाहि सर्वतः सैषाष्टो वसव
महादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्यालक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्ष्या जैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणी इदमथर्वशीर्षं योधीते सपञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा योर्जां स्थापयति शतलक्षं प्रजत्वापि सोर्जासिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विधिस्मृतः दशवारं पठेद् यस्तु सत्य पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्या प्रसादतः सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति एवं वेद इत्युपनिषत् इति श्रीदेव्यथर्वशीर्षं सम्पूर्णम्। श्री देव्यथर्वशीर्षम माँ दुर्गा की अथर्ववेद में वर्णित एक स्तुति है, जिसे हम देवी अथर्वशीर्ष के नाम से भी जानते हैं। चंडी पाठ से पहले इसका पाठ किया जाता है। कवच, अर्गला, कीलक, वेदोक्त रात्रि सूक्तम और तांत्रोक्त रात्रि सूक्तम के बाद इसका पाठ किया जाता है।